नारायणीयम चैप्टर 10। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्बोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयाणि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मिमतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविदानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेति आदौ रुरोध किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरं तम् रुद्राभिसृष्ट भयदाकृतिरुद्रसङ्ग सम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजा सृजतपश्चरमङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनिः पुलः पुलस्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्यां ताभ्यां च मानुषकलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्दिरोगान् नारायण अखिलगुरो भगवन् नमस्ते।